श्रीगुरुभ्यो नमः। श्रीकृष्णशरणाष्टकम्। सर्वसाधनहीनस्य पराधीनस्य सर्वतः पापपीनस्य दीनस्य श्रीकृष्णः शरणं मम। संसारसुखसम्प्राप्तिसन्मुखस्य विशेषतः बहिर्मुखस्य सततं श्रीकृष्णः शरणं मम। सदा विषयकामस्य देहारामस्य सर्वथा दुष्टस्वभाववामस्य श्रीकृष्णः शरणं मम। संसारसर्पदष्टस्य धर्मभ्रष्टस्य दुर्मतेः लौकिकप्राप्तिकष्टस्य श्रीकृष्णः शरणं मम। विस्मृतस्वीयधर्मस्य कर्ममोहितचेतसः स्वरूपज्ञानशून्यस्य श्रीकृष्णः शरणं मम। संसारसिन्धुमग्नस्य भग्नभावस्य दुष्कृतेः दुर्भावलग्नमनसः श्रीकृष्णः शरणं मम। विवेकधैर्यभक्त्यादिरहितस्य निरन्तरं विरुद्धकरणासक्तेः श्रीकृष्णः शरणं मम। विषयाक्रान्तदेहस्य वैमुख्यहृतसन्मतेः इन्द्रियान्वगृहीतस्य श्रीकृष्णः शरणं मम। एतदष्टकपाठेन ह्येतदुक्तार्थभावनात् निजाचार्यपदाम्भोजसेवको दैन्यमाप्नुयात्। इति శ్రీహరిరాయాచార్యవిరచితం శ్రీకృష్ణశరణాష్టకం। నా ఈ ప్రయత్నం మీకు నచ్చినట్లయితే భక్తి అన్లిమిటెడ్ ఛానల్ని సబ్స్క్రైబ్ చేసుకుని మీ అభిప్రాయాలను కామెంట్స్ రూపంలో తెలియజేయండి.